అదిగో అల్లదిగో శ్రీ హరివాసము పదివేలు శేషుల పదదళమయము అదిగో అల్లదిగో శ్రీ హరివాసము పదివేలు శేషుల పదదళమయము అదిగో అల్లదిగో శ్రీ హరివాసము అది వెంకటాచలమకిలోనతము అదిగో బ్రహ్మాదుల కపురూపము అది వెంకటాచలమకిలోనతము అదిగో బ్రహ్మాదుల కపురూపము అదిగో నిత్య నివాస అఖిల మునులకు వెంకటహరణ సంకటహరణ వెంకటరమణ సంకటహరణ అదిగో నిత్య నివాస అఖిల మునులకు అది చూడు అది చూడు ఆనందమయము అది చూడు అది చూడు ఆనందమయము అదిగో నల్లదిగో అది వేళ శేషుల పదదళమయము అదిగో అల్లదిగో శ్రీ హరివాసము కైవల్య పదము కటనకమదిగో శ్రీ వెంకటపతికి సిరులైనది కైవల్య పదము కటనకమదిగో శ్రీ వెంకటపతికి సిరులైనది Attention please, there will be volunteers coming out with rakshas. Please get one for each, and the men are supposed to wear it on the right hand, and they have to tie it to their wife's left hand. Okay, once again, rakshas are being distributed by volunteers. హరివాసము పదివేల శేషుల పదదళమయము అదిగో అల్లదిగో శ్రీ హరివాసము శ్రీ హరివాసము శ్రీ హరివాసము గోపాల గోపికావల్లభ గోవర్ధనోదారక గోవింద
शुभः शय्यावोलमणेन्द्रयत्मणे व्राजित्किरीटोज्ज्वलः श्रीमान् भगवान् पुराणवर्णः कुर्यात् सदा मङ्गलम् प्रज्ञात्तावधान मुहूर्तात्तावधान श्रीलक्ष्मीनारायणध्यानात्तावधान श्रीरामानुजभट्टरार्यशतकोपानन्दसंरक्षकः श्रीसौदर्शनपाञ्चजन्यभरताचार्य महावैष्णवैः वेदैः शास्त्रपुराणवैष्णवकदा तापैः सदा सेवितः पायान्नो भगवान् पुराणपुरुषः कुर्यात् सदा मङ्गलम् सुलग्ना सावधान सुमुहूर्ता सावधान श्रीनारायण ध्यान सावधान वैकुण्ठेन वगत्तनिर्मितमः प्राकारकोट्यामृते रत्नस्तम्भदहस्रकोटिकलितस्थाने महामण्डपे धर्माच्चैतृतयोगपीठवदते देव्यैदमालिङ्गितः श्रीमान्नो भगवान् पुराणवृड कुर्यात् सदा मङ्गलम् प्रज्ञा सावधान मुहूर्ता सावधान श्रीलक्ष्मीनारायण ध्यानात् सावधान प्रासादध्वजदण्डमण्डपमहासौवर्णपीठोन्नतः प्राकारान्तरवावरत्तरुजभिर्जाज्वल्य मनोहरिः सत्यं नित्यमहोत्सवं बहुविधं पक्षं च मासोत्सवं पायान्नो भगवान् पुराणपुरुषः कुर्यात् सदा मङ्गलम् सुलग्ना सावधान सुमुहूर्ता सावधान लक्ष्मीनारायण ध्यान सावधान भारद्वाज वराधरात्रिमुनिभिः हरिदत्काश्यवः श्रीमत्कौशिकमौनिपुङ्गवगणैः मोक्षैकलक्ष्यैः सदा वेदान्तोज्ज्वलपाञ्चरात्रभगवच्छास्तोत्तरेच्छाच्युतः श्रीमान्नो भगवान् पुराणवरुण कुर्यात् सदा मङ्गलम् सुलग्ना सावधान सुमुहूर्ता सावधान श्रीलक्ष्मीनारायण ध्यानात् सावधान श्रीरङ्गे गरुडाचले दिनगिरौ सिंहाचले मन्दिरे वैकुण्ठे कनकाञ्चले गिरिपदौ नारायणाख्याचले लोकालोकपुष्पादयः श्रीभान्नो भगवान् पुराणपुरुषः कुर्यात् सदा मङ्गलम् श्रीलक्ष्मीनारायण ध्यानात् सावधान षष्टितीर्थात्राणां चतुर्दशभुवनानाम् अनेककोटिब्रह्माण्डानाम् इन्द्राज्यमृतवृणवायुव्यकुबेरीशान्याब्जिष्टलोकपरिपालकानाम् अनवरतमणिज्वाज्जल्यमान मौलिवन्दितनारायणवादारविन्दसन्दोहानां त्रयत्रिंशत्कोटिदेवतानां पराशरात्रेयनारदजाबालिवशिष्टगोतमापत्तम्ब सत्याशाणिरण्यकेशवकुम्भोद्भवानां मुनीनां कपिलशुकशौनकयाज्ञवल्क्यभृक्वादीनां मुनीनां गर्भमन्दिरजुगनादिकस्तूपिकमत्यलिङ्गमादात्तान गोपुरप्राकारभजनालयागशालात्यनेकमण्डपानां वाजपेयादिनरुमेधकुसुमेधादि अश्वमेधादियागानां ऋक्कजत्वनालायिरप्रबन्धतर्कमीमांस अष्टदलपुराणानां सप्तशास्त्रभागवत रामायण पाञ्चरात्रादिमहाशास्त्राणां कनकरक्तवरयाङ्गदचन्दनपुष्पाक्षित कुङ्कुमगौरोजनकर्पूरभावनादि शोभनप्रियाणां देवाक्वानजालाप्रवीणोरात्मैकानां अवाञ्छद्वादशां शत्रुंशां च लक्षतं शिखानाम् अनवन्दुवेगादस्तान् उपवेदादुप्रदम्नवदागमदेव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 ाग
Rakshanams, please come forward and collect your own things and bring it forward to the dais. Once again, all those who made different Rakshanams, please go forward, collect them and then bring them over to the stage. Now the next important function is going to be Kanyadanam. Kanyadanam is a very important function, and it is said that your father can have no better prestige and a great opportunity in doing the Kanyadanam than anything else he can achieve. So this is supposed to be the very holiest of the holiest to get the blessings, and therefore Kanyadanam is a very important function for the father of the bride. The ladies will carry all their Rakshanams and they will be preceded by the Nadaswaram playing. They'll go around the entire stage, the entire audience, and then come back here. प्रवरान्वित अच्युतगोत्रोद्भवत्या परब्रह्मशर्मणो नप्त्रे वादिदेवशर्मणपौत्राय प्रद्युम्नशर्मणपुत्राय श्री श्रीनिवासशर्मणे वराय चतुर्वेदशाखाध्यायिनी सौभाग्यविश्वम्बरे निराकारदाकार आकारत्रयानुषेय प्रवरान्वित सौभाग्यगोत्रोद्भवी विश्वम्बरशर्मणो नप्त्रे रत्नाकरशर्मणपौत्रे आकाशराजशर्मणपुत्रे श्री पद्मावतीनाम्नीं कन्यां भूदेवीनाम्नीं कन्यां எல்லாரும் சொல்லுங்க मम कुटुम्बस्य क्षेम स्थैर्य विजय वीर्य आयुः आरोग्य ऐश्वर्य अभिवृद्ध्यर्थं धर्मार्थ काम्यमोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थं श्री वेंकटेश्वर स्वामी प्रीत्यर्थं पद्मावती तिरुकल्याण महोत्सवांग कन्यादानं करिष्ये कन्या कनक संपन्ना कनक